हरिः ॐ गणानां त्वा गणपतिगुं हवामहे कविं कवीनाम् उपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणस्पतान् शृण्वन्नोतिभिः सेदसादनम् प्रणो देवी सरस्वती वाचभिर्वाजिनीवती धीनामवित्रयवतु गणेशाय नमः सरस्वत्यै नमः श्रीगुरुभ्यो नमः हरिः ॐ निधनपतये नमः निधनपदान्तिकाय नमः ऊर्ध्वाय नमः ऊर्ध्वलिङ्गाय नमः हिरण्याय नमः हिरण्यलिङ्गाय नमः सर्वाय नमः सर्वलिङ्गाय नमः दिव्याय नमः दिव्यलिङ्गाय नमः भवाय नमः भवलिङ्गाय नमः शिवाय नमः शिवलिङ्गाय नमः ज्वलाय नमः जललिङ्गाय नमः आत्माय नमः आत्मलिङ्गाय नमः एतत् सोमस्य सूर्यस्य सर्वलिङ्गस्थापयति पाणिमन्त्रं पवित्रम् सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवेनाति भवे भवस्व मां भवोद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमदनाय नमः सर्वभूतगमनाय नमो मनोन्मनाय नमः अघोरेभ्यो थघोरेभ्यो घोरघोरसरेभ्यः सर्वेभ्यः सर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो पुरुषस्य विद्मसहस्राक्षस्य महादेवस्य धीमहि तन्नो रुद्रः प्रचोदयात् तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् तत्पुरुषाय विद्महे चक्रतुण्डाय धीमहि तन्नो नन्दी प्रचोदयात् तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात् तत्पुरुषाय विद्महे महासेनाय धीमहि तन्नः षण्मुखः प्रचोदयात् तत्पुरुषाय विद्महे महासेनाय धीमहि तन्नः षण्मुखः प्रचोदयात् तत्पुरुषाय विद्महे सुवर्णपक्षाय धीमहि तन्नो गरुडः प्रचोदयात् वेदात्मनाय विद्महे हिरण्यगर्भाय धीमहि तन्नो ब्रह्म प्रचोदयात् नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात् वज्रनखाय विद्महे तीक्ष्णदघ्रिष्ठाय धीमहि तन्नो नारसिंह प्रचोदयात् भास्कराय विद्महे महदितिकराय धीमहि तन्नो आदित्य प्रचोदयात् वैश्वानराय विद्महे लालीलाय धीमहि तन्नो अग्नि प्रचोदयात् महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात् कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गे प्रचोदयात् साईश्वराय विद्महे सत्यदेवाय धीमहि तन्नः सर्व प्रचोदयात् साईरामाय विद्महे आत्मा रामाय धीमहि
तन्नो भावा प्रचोदयात् आञ्जनेयाय विद्महे रामदूताय धीमहि तन्नो हनुमत् प्रचोदयात् ॐ शान्ति शान्ति शान्तिः आवदः महद्भारं धातारं सर्वसम्पदः लोकाभिरामं श्रीरामं भूयो भूय नमाम्यहम् आर्तानामार्तिगन्धानां भीदानां भीदनाशनं जगदां कालदण्डं तं रामचन्द्रं नमाम्यहम् नमक्कोदण्डहस्ताय सन्देशधराय च खण्डितालदैत्याय रामाय रावण्यवारणे रामाय रामभद्राय रामचन्द्राय विवसे रघुनाथाय नाथाय सीतायापदये नमः अकृतपृष्ठतत्सैव वाक्षतत्सो महाफलौ आगन्नपूर्णतत्त्वानो राम रामलक्ष्मणो सन्नत्तगवधीकट्ये सामभारुतरोर्जः अच्छन्नमाकृतो नित्यं सामभारुतलक्ष्मणः अच्युतानन्दो गोविन्दनमोच्चारणमेजयात् नस्सन्देशकलारोहा सत्यं सत्यं वदाम्यहं सत्यं सत्यं मनः सत्यामिदमुच्यते वेदाशास्त्रं परं नास्ति दैवं केशवात्भरं हरिरेधरे मोदे व्याधिक्रस्ते जने हरे औषधं चाग्नुदयं देवो नारायणो हरिः आलोट्य सर्वशास्त्राणि विचारितु पुनः पुनः इदमेहं भुवनिष्बन्धं देवो नारायणो हरिः ॐ भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैः दुष्टुभागं सस्तनूभिः यशेमदेवहितं जदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति न पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो वरिष्ठनेमिः स्वस्ति नो बृहस्पतिर्दधातु ॐ शान्ति शान्ति शान्तिः ॐ न कर्मणा न प्रजया धनेन त्यागेनैकेयमृतत्वमानसो हरेण नाकं निहितं गुहायां यद्भ्राजते तद्यतयो विशन्ति ये ब्रह्मलोके धुमरान्तकाले परामृता हरिमुच्यन्ते सर्वे अक्षरं विभावं परमेश्वरबोधं यत्पुण्डरीकं परमस्य सख्यस्थं तत्रापि लग्नं गगनं विशोकस्तस्मिन् जगन्तस्तदुपाधिभव्यं यो वेदादौ परप्रवक्ष्यो वेदान्ते सप्रतिष्ठितः तस्य प्रकृतिरेरस्य यः परं स महेश्वरः ॐ शान्ति शान्ति शान्तिः श्रीगुरुभ्यो नमः हरिः श्री गणेश जय गणेश जय गुरुदेव साई महेश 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 पार्वती नंदन हे परमेश पार्वती नंदन हे परमेश
अंबपति निवासिनी माँ, अंब पाप विमोचनी
सुखिनो भवन्तु समस्तलोका सुखिनो भवन्तु समस्तलोका सुखिनो भवन्तु शांति शांति शांति। जय बोलो भगवान श्री सत्य साई बाबा जी की।